ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्या पारिषद्या परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रुत्वा धर्मानशेषेणं पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तहं कमर्चन्तहं प्राप्नुयुर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुष सततोत्थितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम्। दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। शिरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालायच्छ स्फटिकं मणिनिभैर्मौक्तिकैर्मण्डिताङ्गः। शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः। ॐ विश्वं विष्णु
षट्कारो भूतभव्यभवत्प्रभु भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमात्तिः अव्ययपुरुषः साक्षी क्षेत्रज्योऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वः शिवस्तानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठ स्थविरोधवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतस्त्रिककब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदह्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञ कृतिरात्मवान् सुरेशः शरणन् शर्म विश्वरेताः प्रजाधवः अह संवत्सरो व्यालः प्रत्यय सर्वदर्शनः अजः सर्वेश्वरः सिद्धसिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमना सत्यः समात्मा संहितः समः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषु चिश्रवा अमृतः शाश्वतस्थाणुर्वरारोहो महातपा सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलबल महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् मे आत्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः
रुचिर्दमनोहस सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणशास्ता विश्रुतात्मा सुरारिहा गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्विवाचस्पतिरुदारधिः अग्रणीर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् दावर्तनो निवृत्तात्मा संवृतः समप्रमर्दनः अह संवर्तको वह्निरनीलो धरणीधर सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुविभुः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छ्रुतिः सद्धार्थसिद्धसङ्कल्पः सद्धदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप क्षितिविष्ट्रप्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशिबिन्नुः सुरेश्वरः औषधं जतपः सेतुर्सप्तधर्मपराक्रमः भूतभव्यभवन्नभ पवनः तावनो ननः कामः कामपृक्तान्तः पापः कामपदः प्रहः एकादिकोऽत्रुवावर्को नैक्रमायो महाशरः भद्रश्यो व्यक्तरूपस्य सहस्रजिदनन्तज पुष्टो विशिष्टः शिष्टेष्टः शितन्दीनवुषो वृषः क्रोधः क्रोधवृत्कर्ता विश्ववागुर्महीधरः रक्षितः प्रथितः प्राणप्राणुदो वासवोऽनुजः शताम्निभ्योतिष्ठानमः प्रमत्तः प्रतिष्ठितः स्कन्द स्कन्दधरो धुर्यो वरदो वायुहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्धरः अशोकस्तारणस्तार शूरशौरिर्जनेश्वर अनुकूलशतावर्त पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरभृत् महर्धिर्द्धो वृद्धात्मा महाक्षो गरुडध्वज अतुलः शरभो भीम समयज्ञो हविर्हरि सर्वलक्षणलक्षणयो लक्ष्मीवान् समितिञ्जय विक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः
व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः परद्धित् परमस्पष्टस्तुष्टपुष्ट शुभे क्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुष प्राण प्राणदः प्रणव पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुः सुदर्शनः काल परमेष्ठी परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामख नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीहनः यज्ञैजो महेजश्च क्रतुः सत्रं सताङ्गति सर्वदर्शी विमुक्तात्मा सर्वज्ञोऽद्यामुत्तमम् सुरतः सुमुखः सूक्ष्म सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसच्चरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणम् गभस्ति नेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरु उत्तरो गोपतिर्गोप ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपपिन्द्रो भूरि दक्षिणम् सोमपोऽमृतपः सोमः पुरुजित्पुरुसत्तमः विनयो जयः सत्यसन्धो दाशारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भोनिधिरनन्तात्मा बभूदधिष्यो यन्तकः अजो महारः स्वाभाव्यो जितामित्रहत्प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्द सुषेणः कलन्ताङ्गदि भूयो गभीरो गहनो बुद्धश्चक्रगदाधर वेधास्वाङ्गुजित कृष्णो पुरः सङ्कर्षुणोच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामना भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिः सत्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रद दिविस्तृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः निशाः सावरसाः निर्माणं भीषजं भिषः संन्यासकर्चरशान्दो विश्वाशान्तिः करायण सुधाम्बशान् विरसष्कार मोदः गुहलेशन मोहितो गोमुदिर्गोपा विषभाक्षो विषभिरा अनिवर्तीमि विविक्तातो संक्षेपाक्षेणो लक्षणः श्मी
श्रीमतावरः श्रीधर श्रीशो श्रीनिवास श्रीनिधि श्रीनिधानः श्रीधर श्रीकर श्रिय श्रीमान्नो वित्तयाश्रयः सूक्ष्मस्कन्दशतानन्दो वन्दे ज्योतिर्बलेश्वरः विजितात्मा विधेयात्मा सत्तिर्तिष्ठन् संशयः बुद्धिर्नः सर्वतश्चक्षुरजीश शाश्वतस्तरः भूषयो घोषया कोटिर्विशोकशोकयाशरः अर्चिष्मालर्चिपक्तिरहो विशुद्धात्मा विशोधरः अनिरद्धो प्रतिरथ प्रत्युलोहितविक्रमः कालनेमिनिः वीरशौरिशूरजनेश्वर त्रिलोकात्मा त्रिलोकेश केशव केशिह हरि कामदेव कामपालकामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाप्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यपुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिसत्कृतिसत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवाससुयामुनः भूतावासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकः सवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृताशिरचलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकतृत् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतामवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रज चतुर्बाहुश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्नभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकशारङ्गः सुतन्तुस्तन्तुवरमहरः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरुक्षोभ्यः सर्ववागीश्वरेश्वरः
महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृताशोऽमृतवपुः सर्वगीयः सर्वधामुखः सुलभः सुरतः सिद्धः शत्रुजिच्छत्रुतापनः न्यक्रोधोदुम्बरोऽश्वत्थश्चानुरन्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कृशस्थूलो गुणं वृन्निर्गुणो महान् अत्रुतस्वत्रुतस्वास्य राघवंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः दधर्धरो धनुर्वेदो दन्दोदमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः अभिप्रायः प्रियरहोरः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिरहतः विभुः रविर्विरोचनः सूर्यः सविता रविलोचवः तनुमुतरोः तनुक्तोक्ता सुखनो नैक्रजो प्रजः अभिर्विमोस्तनामर्षेणोपानुष्ठावमद्भुतः सनात्सरातनपमः कपिनः कमरङ्गनः स्वस्ति नः स्वस्तिकृत् स्वस्ति स्वस्तिनो स्वस्ति नः शिरः वरुत्रः पुण्डरीचक्री विक्रमोर्जितशासन शततिगः शतसः शिशिरः शिरधरीकरः अक्रूरः पेशनो दक्ष दक्षिरक्षरम्बरः विभक्तमोहे भवयः पुण्यश्रवाकीर्करम् पत्तारनो नष्टिरिह पुन्नारः सप्ननाशनः वीरहारक्षरः सन्तो जीवरः परिलस्थिरः पदम्बो पुरन्तश्रीयजितमन्योपहापः चतुरश्रः शरीरात्मा विलिशोल्यादिशोलिशः विष्णोर्नाम सहस्रं य पठेत् श्रद्धयान्वितः सोमेध्यानाप्नुयात् क्वापि न च स्याद्यदि दुर्गतिः वेदान्तगो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्य शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान्य सदा उत्थाय शुचिस्तद्गतमानस सहस्रं वासुदेवनाम्नां श्रुत्वा भक्त्या नरोर्चयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति
भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्धोऽच्युते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदध दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायण सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधियानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखशान्ति श्रीतृतिस्मृतिकीर्तनया न क्रोधो न च मात्सर्यं न लोभो न शुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे दिवसचन्द्रार्कनक्षत्रा खं दिशो भूरमहो दधे वासुदेवस्य वीर्येण विद्रुतानि महात्मनः ससुरासुरगन्धर्वं सायक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनो बुद्धि सत्त्वं तेजो बुरं धृति वासुदेवात्मकान्यहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दना एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्व्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुं व्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु
प्रचोदयात्